हरिः ओम् इदं विष्णुर्वीरक्रमेत्रेधानि दधे पदम् समूढमस्य पाग्गुसुरे सवाः विष्णोरराटमसि विष्णोः अश्नक्त्रेस्तु विष्णोः स्यूरसि विष्णोरध्रुवोऽसि वैष्णवमसि विष्णवे तवा सशङ्गजकरं सकरेटकुण्डलं सपीतवसरं सरसेरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं महायोगपीठे तटे भीमरथ्या वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले चरणकमलेभ्यो नमः। दिव्यचन्दनं समर्पयामि त्वाङ्गन्धर्वा अखनौ स्वामीन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमो राजा विद्वान्यक्ष्मा दमुच्चत चन्दनं समर्पयामि चन्दनस्योपरि अक्षराम् अक्षन्नमे मदन्दैषवप्रिया अधूखत अस्तोखत स्वभानवो विप्राणविष्टयामते जोजान्विन्द्रते हरे चन्दनस्योपरि अक्षरान् समर्पयामि अहिरिव भोगैः पर्जेति बाहुञ्जाय हेतिम्बरि बाधमानः हस्तगुणो बिडवापयूनानि विद्वान् पुमान् पुमाग्गुसं परिपातु विश्वतः हरिद्रा कुङ्कुमाक्त सकल सौभाग्यमङ्गलद्रव्याणि समर्पयामि ओखरेः प्रतिमोदधवं मुखपवतेः प्रसूवरेः अश्वा इव सजितवरेर्बेरुधः पार इष्णवः ऋतुकालोद्भवानि पुष्पाणि समर्पयामि सायंकाले नैवेद्यं निवेदयामि।